హరి ఓం నమశివాయ మల్లు బ్లాగ్స్ విత్ అద్వికా ఛానల్కి స్వాగతం సుస్వాగతం శ్రీ శాస్తా పంచరత్నం శాస్త అనగా అయ్యప్పకు మరొక నామం శాస్తా అని కూడా అంటారు అయ్యప్ప పంచరత్నం లోకవీరం మహాపూజ్యం సర్వరక్షాకరం शास्तारं प्रणमाम्यहम् विप्रपूज्यं विश्ववन्ध्यं विष्णुशम्भो प्रियं सुतं क्षिप्रसादनिरतं शास्तारं प्रणमाम्यहम् मत्तमाताङ्गगमनं कारुण्यमृतपूरितं सर्वविघ्नहरं देवं शास्तारं प्रणमाम्यहम् अस्मत्युल्लेश्वरं देवमस्मत् शत्रुनिविनाशनम् अस्मदिष्टप्रधातारं शास्तारं प्रणमाम्यहम् पाण्येशवंशतिलकं केरले केलिविग्रहम् आर्तत्राणपरं देवं शास्तारं प्रणमाम्यहम् पञ्चरत्नाक्यमेतोद्यो नित्यं शुद्ध पटेन्नरः तस्य प्रसन्नो भगवान् शास्ता वसति मानसे इति श्रीशास्तपञ्चरत्नम् अत शास्तानमस्कारश्लोकः त्रयम्बकपुरादिशं घनाधिपसमन्वितं गजारूढमहं वन्दे शास्तारं प्रणमाम्य शिववीर्यसमुद्भूतं श्रीनिवासतनुद्भवं शिखिवाहानुजं वन्दे शास्तारं प्रणमाम्यहं यस्य धन्वन्तरिर्माता पिता देवो महेश्वरः तं शास्तारमहं वन्दे महारोगनिवारणम् भूतनाद सदानन्द सर्वभूतदया परा रक्ष रक्ष महाबाहो शास्त्रे तुभ्यं नमोन्नमः